नमो भगवते वासुदेवाय। अथ पंचसप्ततितमोऽध्यायः। राजोवाच अजातशत्रोस्तं दृष्ट्वा राजसूयमहोदयं सर्वे मुमुदिरे ब्रह्मन् नृदेवा ये समागताः। दुर्योधनं वर्जयित्वा राजानः सर्षयः सुराः। इति श्रुतं नो भगवंस्तत्र कारणमुच्यताम्। ऋषिरुवाच पितामहस्य ते यज्ञे राजसूये महात्मनः बान्धवाः परिचर्यायां तस्यासन् प्रेमबन्धनाः। भीमो महानसाध्यक्षो धनाध्यक्षः सुयोधनः सहदेवस्तु पूजायां नकुलो द्रव्यसाधने गुरुशुश्रूषणे जिष्णुः कृष्णः पादावने जने परिवेषणे द्रुपदजा कर्णो दाने महामनाः युयुधानो विकर्णश्च हार्दिक्यो विदुरादयः बाल्लीकपुत्रा भूर्याद्या ये च सन्तर्दनादयः निरूपिता महायज्ञे नानाकर्मसु ते तदा प्रवर्तन्ते स्म राजेन्द्र राज्ञः प्रियचिकीर्षवः ऋत्विक्सदस्य बहुवित्सु सुहृत्तमेषु स्विष्टेषु सुनृतसमर्हणदक्षिणाभिः चैद्ये च सात्वतपतेश्चरणं प्रविष्टे चक्रुस्ततस्त्वभृथस्नपनं द्युनद्यां मृदङ्गशङ्खपणव धुन्धुर्यानकगोमुखाः वादित्राणि विचित्राणि नेदुरावभृथोत्सवे नर्तक्यो न नृतुर्हृष्टा गायका यूथसो जगुः वीणा वेणुतलोन्नादस्तेषां सदिवमस्पृशत् चित्रध्वजपताकाग्रैरिभेन्द्रस्यन्दनार्वभिः स्वलङ्कृतैर्भटैर्भूपा निर्ययुरुक्ममालिनः यदुसृञ्जयकाम्बोज कुरुकेकयकोसलाः कम्पयन्तो भुवं सैन्यैर्यजमानपुरःसराः सदस्यर्त्विग्द्विजश्रेष्ठा ब्रह्मघोषेण भूयसा देवर्षिपितृगन्धर्वास्तुष्टुवुः पुष्पवर्षिणः स्वलङ्कृता नरा नार्यो गन्धस्रग्भूषणाम्बरैः विलिम्पन्त्योऽभिषिञ्चन्त्यो विजह्रुर्विविधैरसैः तैलगोरसगन्धोदहरिद्रासान्द्रकुङ्कुमैः पुंभिर्लिप्ताः प्रलिम्पन्त्यो विजह्रुर्वारयोषितः गुप्ता निर्भिर्निरगमन्नुपलब्धुमेतद् देव्यो यथा दिवि विमानवरैर्नृदेव्यः तामातुलेयसखिभिः परिषिच्यमानाः सव्रीडहासविकसद्वदना विरेजुः तादेवरानुतसखीन् शिशिचुर्धृतिभिः क्लिन्नाम्बरा बिवृतगात्रकुचोरुमध्याः औत्सुक्यमुक्तकबराच्यवमानमाल्याः क्षोभं दधुर्मलधियां रुचिरैर्विहारैः ससम्राड्रथमारूढः सदस्वं रुक्ममालिनं व्यरोचत स्वपत्नीभिः क्रियाभिः कर्तुराडिव पत्नी संयाजा बभृथ्यैश्चरित्वा तेतमृत्विजः आचान्तं स्नापयाञ्चक्रुर्गङ्गायां सह कृष्णया
देवदुन्दुभयो नेदुर्नरदुन्दुभिः समम् मुमुचुः पुष्पवर्षाणि देवर्षिपितृमानवाः सस्नुस्तत्र ततः सर्वे वर्णाश्रमयुता नराः महापातक्यपि यतः सद्यो मुच्येत किल्बिषात् अथ राजा हते क्षौमे परिधाय स्वलङ्कृतः ऋत्विक्सदस्य विप्रादीनानरचाभरणाम्बरैः बन्धुज्ञातिनृपान्मित्र सुहृदोऽन्याश्च सर्वशः अभीक्षणं पूजयामास नारायणपरो नृपः सर्वे जनाः सुररुचो मणिकुण्डलस्रग् उष्णीशकञ्चुकदुकूलमहार्घ्यहाराः नार्यश्च कुण्डलयुगालकबृन्दजुष्ट वक्त्रश्रियः कनकमेखलया विरेजुः अथर्त्विजो महाशीलाः सदस्या ब्रह्मवादिनः ब्रह्मक्षत्रियविट्शूद्रा राजानो ये समागताः देवर्षिपितृभूतानि लोकपालाः सहानुगाः पूजितास्तमनुज्ञाप्य स्वधामानि ययुर्नृप हरिदासस्य राजर्षे राजसूयमहोदयं नैवातृप्यन् प्रशंसन्तः पिबन्मर्त्योऽमृतं यथा ततो युधिष्ठिरो राजा सुहृत्सम्बन्धिबान्धवान् प्रेम्णा निवासयामास कृष्णं च त्यागकातरः भगवानपि तत्राङ्गन्यवात्सीत्तत्प्रियङ्करः प्रस्थाप्य यदुवीरांश्च साम्बादींश्च कुशस्थलीम् इत्थं राजा धर्मसुतो मनोरथमहार्णवं सुदुस्तरं समुत्तीर्य कृष्णेनासीद्गतज्वरः एकदान्तःपुरे तस्य वीक्ष्य दुर्योधनः श्रियम् अतप्यद्राजसूयस्य महित्वं चाच्युतात्मनः यस्मिन्नरेन्द्रदितिजेन्द्रसुरेन्द्रलक्ष्मीर्नानाविभान्ति किल विश्वसृजोपक्लिप्ताः ताभिः पतीन् द्रुपदराजसुतोपतस्थे यस्यां विषक्तहृदयः कुरुराडतप्यत् यस्मिंस्तदा मधुपतेर्महिषी सहस्रं श्रोणीभरेण शनकैः क्वणदङ्घ्रिशोभं मध्ये सुचारुकुचकुङ्कुमशोणहारं श्रीमन्मुखं प्रचलकुण्डलकुन्तलाढ्यं सभायां मयक्लिप्तायां क्वापि धर्मसुतोऽधिराट् वृतोऽनुजैर्बन्धुभिश्च कृष्णेनापि स्वचक्षुषा आसीनः काञ्चने साक्षादासने मघवानिव पारमेष्ठ्यश्रियाजुष्टः स्तूयमानश्च वन्दिभिः तत्र दुर्योधनो मानी परीतो भ्रातृभिर्नृप किरीटमालिन्यविशदसिहस्तः क्षिपन् रुषा स्थलेऽभ्यगृह्णाद्वस्त्रान्तं जलं मत्वा स्थले पतत् जले च स्थलवद्भ्रान्त्या मयमाया विमोहितः जहास भीमस्तं दृष्ट्वा स्त्रियो नृपतयो परे निवार्यमाणा अप्यङ्गराज्ञा कृष्णानुमोदिताः सव्रीडितो वाग्वदनो रुषा ज्वलन् निष्क्रम्य तूष्णीं प्रययौ गजाह्वयम् हाहेति शब्दः सुमहानभूत् सता
मजातशत्रुर्विमना इवाभवत् बभूव तूष्णीं भगवान् भुवो भरं समुज्जिहीर्षुर्भ्रमति स्म यदृशा एतत्ते विहितं राजन् यत्पृष्टोऽहमिह त्वया सुयोधनश्च दौरात्म्यं राजसूये महाक्रतौ। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे दुर्योधनमानभङ्गो नाम पञ्चसप्ततितमोऽध्यायः।